योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम शांतिः शांतिः शांतिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः भगवन्तः रसराजप्रभवः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं वैशाखमासे शुक्लपक्षे पूर्णिमायां सोमवासरे एतदनुसारं मे मासस्य 12 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति परमात्मनः महान् अनुग्रहः। तर्हि सर्वादौ मङ्गलाचरणपूर्वकम् एतस्य मङ्गलसत्रस्य अस्माभिः शुभारम्भः विधीयते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अध्यासनिरास प्रकरणे भगवत्पादाः मिथ्याज्ञानात् कथं निवृत्तिर्भवति, मोहात् कथं निवृत्तिर्भवति, एवं च अज्ञानेन आवृतम् इदं ज्ञानं केन प्रकारेण पुनः प्रकाशितं भवति तन्निवारणाय इदम् अध्यासप्रकरणं प्रयच्छन्ति। तत्र एकः श्लोकः अस्माभिः ज्ञातः। स्वात्मन्येव सदा स्थित्वा मनो नश्यति योगिनः वासनानां क्षयश्चातः स्वाध्यासापनयं कुरु। केन प्रकारेण अध्यासनिवारणं कर्तुं शक्यते, तर्हि एकः उपायः दर्शितः, स्वस्मिन् स्थेयं। तेन कः लाभः, तर्हि तेन मनोनाशः। तेन कः लाभः, वासनानां क्षयः। तेन च का फलश्रुतिः, तर्हि अध्यास अपनयनम् इति तत्र सोपानानि दर्शितानि। इतः परम् अग्रे भगवत्पादाः कथयन्ति, तमोद्वाभ्यां रजः सत्त्वात् सत्त्वं शुद्धेन नश्यति तस्मात् सत्त्वमवष्टभ्य स्वाध्यासापनयं कुरु। एवं प्रकारेण इदं पद्यं वर्तते।
तमः द्वाभ्यां रजः सत्वात् सत्व शुद्धेन नश्यति तस्मात् सत्वम् अवष्टभ्य स्व अध्यासपनयन् अपनयं कुरु इति पदच्छेदः वर्तते। वस्तुतः एतस्मिन् श्लोके भगवत्पादाः गुणयात्रां दर्शयन्ति। मनुष्यस्य आधीनता वर्तते गुणेषु। अस्मासु साम्राज्यं वर्तते न केवलं परमात्मनः अपितु प्रकृतेरपि। तर्हि वयं गुणाधीनाः एवं च परमात्मा गुणाधीशः। परमात्मनः नियंत्रणे या प्रकृतिः कार्यं करोति सा प्रकृतिः त्रिविधा वर्तते। सत्व रज तमो युता प्रकृतिः वर्तते। अतः भगवान श्री कृष्णः भगवद्गीतायां निगदति मामेव ते प्रपद्यन्ते मायामेतां तरन्ति ते। प्रकृतिः अर्थात परमात्मनः एका माया, त्रिगुणात्मिका सृष्टिः। तर्हि मिथ्याज्ञानस्य नाशः कर्तव्यः वर्तते। तर्हि तदर्थमपि भगवत्पादाः कथयन्ति आदौ तमोगुणस्य, तदनन्तरं रजोगुणस्य, ततश्च सत्वगुणस्य नाशः भवति। एवं च यदा मनुष्यः पूर्णरूपेण सत्वात् शुद्धः वा सत्वेन शुद्धः भवति, तस्य चित्तं निर्मलं भवति, गुणरहितं भवति, गुणातीतं भवति, गुणशून्यं भवति। पश्चात् आत्मसाक्षात्कारः भवति। शास्त्रेषु विविधाः उपायाः दर्शिताः सन्ति आत्मज्ञानस्य। तत्र एकः उपायः वर्तते चित्तशुद्धिः। प्रयत्नाः अस्माभिः कर्तव्याः सन्ति चित्तशुद्ध्यै। आत्मज्ञानाय प्रयत्नाः न कर्तव्याः, आत्मसाक्षात्काराय प्रयत्नाः न कर्तव्याः। प्रयत्नानां प्रारम्भः भवति यदा चित्तशुद्धिः भवति, अर्थात् चित्तशुद्धेः आत्मसाक्षात्कारस्य प्रारम्भो भवति। तर्हि पुनः प्रश्नः भवति, आदौ चित्तशुद्धिः कर्तव्या भवति, तर्हि चित्तशुद्धिः केन प्रकारेण भवति? तदर्थं किं कर्तव्यं भवति? तदर्थं का यात्रा? तदर्थं के उपायाः? तर्हि तदर्थं काचित् एका गुणयात्रा अस्माभिः कर्तव्या भवति। मनुष्यस्य स्वभावः। श्रीमद्भागवत महापुराणे उक्तं वर्तते, देहोऽयं पाञ्चभौतिकः। अयं देहः पाञ्चभौतिकः अस्ति। अर्थात् पंचमहाभूतैः यद्यद् निर्मितं वर्तते, पंचमहाभूतेभ्यः यद्यद् सृष्टं तत्सर्वं गुणाधीनं वर्तते। तत्र सर्वत्र गुणानां साम्राज्यम् अस्ति। तत्र सत्वगुणोऽपि भवति, रजोगुणोऽपि भवति, तमोगुणोऽपि भवति। यत्र यत्र भगवतः स्वरूप निर्माण विषये वा स्वरूप विषये चर्चा अस्ति, तत्र तत्र उक्तमस्ति यत् परमात्मनः देहः पंचमहाभूतेभ्यः निर्मितः नास्ति इति कृत्वा प्रकृतेः तत्र सत्ता नास्ति इति कृत्वा त्रयाणां गुणानां तत्र उपस्थितिरेव न भवति, त्रयः गुणाः तत्र न भवन्ति। किन्तु अस्मासु साम्राज्यं वर्तते प्रकृतेः। तन्निवारणाय उपायः कर्तव्यः वर्तते सर्वादौ। तर्हि अत्र भगवत्पादाः कथयन्ति, अस्मासु याः विविधाः वासनाः भवन्ति, काश्चन वासनाः तमोगुणयुताः भवन्ति, काश्चन वासनाः रजोसम्पन्नाः भवन्ति, एवं च काश्चन वासनाः सात्विकवासनाः अपि भवन्ति।
यथा अत्र अहं तु तथा आकलयामि यद् एतस्मिन् एकस्मिन् श्लोके श्रीमद्भागवत महापुराणस्य सप्तमस्कन्धः आगच्छति। तत्र असद्वासना प्रकरणे हिरण्यकशिपोः 5 अध्यायाः निरूपिताः सन्ति। सद्वासना प्रकरणे प्रह्लादस्य 5 अध्यायाः निरूपिताः सन्ति। मिश्रवासना प्रकरणे मनुष्याणां 5 अध्यायाः तत्र प्रतिपादिताः सन्ति भगवता वेदव्यासेन। त्रयाणामपि नाशः अस्माभिः कर्तव्यः वर्तते। प्रश्नः भवति सत्त्वगुणस्यापि नाशः कर्तव्यः। आम्, सात्विक्यः अपि वासनाः भवन्ति। भगवत्पादाः कथयन्ति चित्तशुद्धं तदा भवति, आत्मसाक्षात्कारः तदा भवति यदा सत्त्वगुणोऽपि न भवति। तर्हि वस्तुतः अद्य तु अस्माकम् इदं कार्यं भवति। श्रीमद्भगवद्गीतायाः यः 14 वर्तते तस्य सम्यक् प्रकारेण अध्ययनम् अद्य कर्तव्यं भवति। पाठः कर्तव्यः न्यूनातिन्यूनं वारद्वयं। 14 अर्थात् गुणत्रयविभागयोगः। तत्र भगवता श्रीकृष्णेन त्रयाणां गुणानां सुविस्तृततया चर्चा कृता वर्तते। त्रयाणां गुणानां किं तात्पर्यं, किं लक्षणं, किं कार्यं, एतत् सर्वं ज्ञेयमस्ति चेत् एकः अयं 14 पर्याप्तः वर्तते। एवं च द्वितीयमपि एकं साधनं प्रदत्तं वर्तते, सांख्यकारिका। ईश्वरकृष्णेन रचिता सांख्यकारिका वर्तते। सांख्यदर्शनस्य अयम् एकः प्रमुखः ग्रन्थः वर्तते। श्रीमद्भागवत महापुराणे 3. स्कन्धे यदा कपिलमुनिः स्वमातरम् उद्दिश्य उपदिशति तस्मिन् समयेपि सांख्यशास्त्रस्य चर्चायां त्रयाणां गुणानां किं स्वरूपं, गुणस्वरूपं सः प्रतिपादयति भगवान् कपिलः। अतः तत्प्रकरणमपि अत्र उपकर्तुं शक्नोति। किन्तु अत्र भगवत्पादा एकेन अनुष्टुप् छन्दसा तन्निरूपयन्ति। यदि आत्मसाक्षात्कारः अपेक्षितः वर्तते तर्हि तत्रादौ चित्तशुद्धिः परमावश्यकी। चित्तशुद्ध्यै गुणानां ह्रासः, नाशः, अनुपस्थितिः। यदा अहं तमोगुणेन भवामि, यदा अहं रजोगुणेन भवामि, यदा अहं सत्त्वगुणेन भवामि, तादृशी स्थितिरपि एकवारम् आगच्छति। एवं च तादृशी स्थितिः आगच्छति इति कृत्वा एव तस्याः स्थितेः वर्णनम् अस्ति। नान्यथा एतद्वर्णितं न स्यात्। कदाचित् अस्माकं चेतसि, अस्माकं मनसि प्रश्नः भवेत्, किं सत्त्वगुणस्यापि नाशः? तर्हि आम्, सत्त्वगुणस्यापि नाशः। तर्हि अत्र भगवत्पादाः कथयन्ति यदा मनुष्यः पूर्णसत्त्वसम्पन्नः भवति, एवं च सत्त्वगुणेऽपि लिप्सा न भवति। शास्त्रेषु सत्त्वगुणस्य महिमा गीतः वर्तते, किन्तु सत्त्वगुणेन सह अस्माकं मोहः यदि दृढः भवति चेत् सापि एका आसक्तिः वर्तते। सत्त्वगुणस्य मया बहुधा महिमा श्रुतः अस्ति, मया सत्त्वगुणः बहुधा श्रुतः वर्तते। यद् एतादृशः सत्त्वगुणः, एतादृशः सत्त्वगुणः, सत्त्वगुणे इदं भवति, सत्त्वात् सञ्जायते ज्ञानम् इति मया श्रुतमस्ति। यदि ज्ञानप्राप्तिः कर्तव्या चेत् सत्त्वगुणे स्थातव्यं भवति। ऊर्ध्वं गच्छन्ति सत्त्वस्था, मध्ये तिष्ठन्ति राजसा, जघन्यगुणवृत्तिस्था, अधो गच्छन्ति तामसाः। तर्हि यदि ऊर्ध्वगमनं कर्तव्यमस्ति चेदपि सत्त्वगुणः आवश्यकः वर्तते। तर्हि एवं प्रकारेण ज्ञानप्राप्त्यै ऊर्ध्वगत्यै सत्त्वगुणः आवश्यकः चेत् अस्माकं मनसि सत्त्वगुणं प्रति एकः सद्भावः विशिष्टः भवति। यद्मया यथा कथमपि सत्त्वगुणे स्थातव्यं भविष्यति, येन मम ज्ञानलाभः, येन मम ऊर्ध्वगतिः भविष्यति। तर्हि शास्त्राणि कथयन्ति सापि एका आसक्तिः वर्तते। अतः एकं वाक्यम् अस्माभिः सदा सर्वदा मनसि धर्तव्यं भवति। तद्वाक्यमस्ति उत्तमा सहजावस्था।
इदं वाक्यं यदा स्थिरं भवति तदानीं तथा वक्तुं शक्यते यत् तमोगुणः आगच्छति, प्रकृतिः अस्ति, मनुष्यस्य स्वभावः वर्तते, मनुष्यस्य शरीरनिर्माणे तमोगुणस्यापि व्ययः सञ्जातः वर्तते, परमात्मना प्रकृत्या वा तत्र उपयोगः कृतः वर्तते तमोगुणस्य इति कृत्वा अस्माकं जीवनेपि तमोगुणः स्थास्यति। तर्हि अस्माभिः स्वीकर्तव्यः भवति, सः तमोगुणः अपि स्वीकर्तव्यः भवति। यथा तमोगुणस्य अधिष्ठाता भगवान् शङ्करः अस्ति चेत् अस्माभिः शङ्करस्य आराधना तु क्रियते एव, उपासना क्रियते एव, किन्तु किं दायित्वं? तर्हि प्रलयकार्यं कर्तुं यदा भगवान् शङ्करः तमोगुणस्य आश्रयं करोति तद्वदस्माभिः साक्षात् तमोगुणस्यैव संहारः कर्तव्यः वर्तते। भगवान् शङ्करः तमोगुणेन सर्वं संहरति, अस्माभिः तमोगुणः संहरणीयः। किन्तु यदा भगवान् शङ्करः तमोगुणेन प्रलयं करोति तस्मिन् समयेपि भगवतः शङ्करस्य चित्ते चेतसि तमोगुणः न भवति, लीलामात्रेण तत्कार्यं करोति। तद्वद् रजोगुणः अपि अस्माकं जीवने आवश्यकः, कारणं रजोगुणेनापि इदं शरीरं निर्मितं वर्तते, अतः समये समये पुनः रजोगुणोत्पत्तिः अपि भवति। तद्वत् सत्त्वगुणस्यापि आविर्भावः भवति। किन्तु यथाशक्यम् अस्माभिः तादृश आयासः कर्तव्यः भवति, अभ्यासेन भवति। यथा भगवता उक्तं वर्तते, अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। तर्हि अभ्यासः कर्तव्यः भवति। तर्हि सर्वप्रथमा अवस्था तु तादृशी वर्तते यदि एकस्मिन् अपि गुणे मम आसक्तिः न भवतु। यदा यः गुणः मयि आरूढः भवति तदानीं मया तस्य स्वीकारः कर्तव्यः वर्तते। साक्षिभावेन सः गुणः मया द्रष्टव्यः वर्तते। अहं यदि न जानामि यदि इदानीं मम चित्ते कस्य गुणस्य विकासः सञ्जातः वर्तते, इदानीं मयि कः गुणः आरूढः सञ्जातः वर्तते, सा अज्ञानता अस्ति, तद् मिथ्याज्ञानं वर्तते, सा माया वर्तते। किन्तु यदा अहं तमोगुणे भवामि चेदपि अहं जानामि यदहं तमोगुणे अस्मि चेद् अयमपि प्रभावः वर्तते सत्त्वगुणस्य। यदा रजोगुणः चलति अस्माकं जीवने, अस्माकं दिवसे, अस्माकं शरीरे, तदानीमपि ज्ञातुं शक्यते, अस्माकं साक्षिभावेन तद्दर्शनम् आवश्यकं यद् इदानीम् अहं रजोगुणे अस्मि। अतः समये समये अस्माभिरेव स्वस्मै प्रष्टव्यं। किं प्रष्टव्यम्? इदानीं कस्मिन् गुणे इति प्रष्टव्यम्। भो महाशय, इदानीं त्वं कस्मिन् गुणे असि? पश्चात् यदि अस्माभिः उत्तरं प्राप्यते यदि इदानीम् अहं तमोगुणे अस्मि वा रजोगुणे अस्मि वा सत्त्वगुणे अस्मि चेत् तदपि एकं सौकर्यं वर्तते, सापि एका उत्तमा स्थितिः अवस्था वर्तते। कदाचित् वयं तमोगुणे भवामः, वयं न जानीमः तमोगुणे वयं स्मः। क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। एतत् पद्यं यदा अस्माकं क्रियायां भवति, आचरणे भवति, तदानीं ज्ञातुं न प्रभवामः यद् इयं स्थितिः तु तमोगुणस्य वर्तते, अर्थात् इदानीम् अहं तमोगुणे अस्मि, तद्ज्ञानमपि न भवति। गुणानां ज्ञानमपि यदि अस्माभिः साक्षिभावेन क्रियते, पश्चात् भवतु भवन्तः तत्र तस्मिन् गुणे रममाणाः सन्ति चेत् नास्ति कष्टं, किन्तु ज्ञानं तु अस्ति। यथा इदानीम् अस्माभिः इदं व्याख्यानं श्रूयते, अस्माकं हस्ते कदाचित् विवेकचूडामणिः अस्ति, एकेन स्थिरासनेन वयम् उपविष्टाः, भगवत्पादानां सन्निधिं सम्प्राप्य अस्माभिः इदानीं सात्विकी चर्चा क्रियते। अध्यासनिवारणप्रकरणं यदस्ति तस्मिन् प्रकरणे अध्यासनिवारणाय के उपायाः निर्दिष्टाः सन्ति तद्वयं ध्यानेन शृण्मः। इदानीं कदाचित् अस्माकं चित्तं स्थिरं वर्तते, एकाग्रभावेन अस्माभिः इदं श्रूयते। यदि इदम् अनुभूयते चेत् अस्माभिः स्वीकर्तव्यं भवति यद् अस्माकं स्थितिः वर्तमाने सत्त्वगुणे अस्ति।
मया यद्यदुच्यते वा भवन्तः कथयन्ति भवद्भिः यद्यदुच्यते तत्तदस्माभिः सम्यक् प्रकारेण अवगम्यते। वयं शृण्मः, वयं ध्यानेन शृण्मः, कुत्र चर्चा भवति, कस्य ग्रन्थस्य सन्दर्भः प्रदत्तः, भगवद्गीतायाः किं वचनम् आगतम्, एतत् सर्वं वयं ध्यानेन शृण्मः। तर्हि एतस्य एकः अर्थः भवति, इदानीं वयं सत्त्वगुणे स्मः। अत्र भगवत्पादाः कथयन्ति यदा त्रयाणामपि गुणानां नाशः भवति, तमोद्वाभ्यां रजःसत्त्वात् सत्त्वं शुद्धेन नश्यति, तस्मात् सत्त्वमवष्टभ्य। यदि अधिकः आश्रयः स्वीकर्तव्यः वर्तते चेत् सत्त्वगुणस्य आश्रयः स्वीकर्तव्यः। अस्माभिः विचार्यते 24 होरात्मकः कालः दिवसस्य भवति, तर्हि 8 होरात्मकः त्रिविधः कालः भवति। 8 होरात्मकः कालः भवतु तमोगुणस्य प्रारम्भदशायाम्, 8 होरात्मकः कालः भवतु रजोगुणस्य, 8 होरात्मकः कालः भवतु सत्त्वगुणस्य। शनैः शनैः किं कर्तव्यं भवति, रजोगुणस्य तमोगुणस्य यः 8 होरात्मकः कालः भवति सः शनैः शनैः न्यूनः कर्तव्यः, एवं च सत्त्वगुणस्य यः कालः अस्ति तत्र वृद्धिः कर्तव्या। इदं यदि क्रियते चेत् इयम् अवस्था आगच्छति, या अवस्था अत्र भगवत्पादैः वर्णिता वर्तते। अत्र सत्त्वम् अवष्टभ्य, अत्र अवष्टभ्य इति महत्त्वपूर्णः शब्दः वर्तते। सत्त्वगुणस्याश्रये सत्त्वगुणस्यावलम्बनं कृत्वा सत्त्वम् आश्रित्य सत्त्वाधारेण इदं सर्वं भवितुमर्हति। तर्हि सत्त्वगुणः कीदृशः भवति, किं च स्वरूपं सत्त्वगुणस्य, शास्त्राणि कथयन्ति सत्त्वगुणे भवतु सत्त्वगुणे भवतु, किन्तु सत्त्वगुणः कीदृशः भवति तत्तु एकवारं परिचाययन्तु। तदर्थं श्रीमद्भगवद्गीतायाः 14 वर्तते। अद्य अस्माभिः यदि ध्यानेन आवर्तनं क्रियते, तस्य पाठः क्रियते चेत् पुनः कदाचित् श्वः तस्मिन् विषये विस्तृतां चर्चां कर्तुमपि शक्यते। किन्तु यदा गुणत्रयस्य चर्चा भवति, एवं च भगवद्गीतायाः 14 यः वर्तते तस्य स्मरणं न भवति, तस्य उल्लेखः न क्रियते चेत् सा चर्चा अपूर्णा अस्ति। कारणं परमात्मना यः गुणाधीशः अस्ति तेन गुणानां चर्चा कृता वर्तते। वस्तुतः तत्र आश्चर्यमस्ति, परमात्मनि त्रयः गुणाः न सन्ति, किन्तु तथापि ते त्रयः गुणाः कीदृशाः सन्ति स परमात्मा एव निगदति, परमात्मा एव प्रतिपादयति। तर्हि एवं प्रकारेण अत्र अस्माभिः ज्ञेयं वर्तते यत् यदा सत्त्वगुणेन वयं तिष्ठामः, सत्त्वगुणे अस्माकं स्थितिर्भवति, पश्चात् किं भवति, पश्चात् अध्यासनिवारणं भवति। यथा भगवद्गीतायां पुनरेकवारम् अहं भगवद्गीतामाश्रित्य कथयामि, सत्त्वात् संजायते ज्ञानम्। अस्माभिः विचार्यते यदा ज्ञानं भविष्यति तदानीम् अहं सत्त्वगुणे भविष्यामि। शास्त्रं कथयति यदा त्वं सत्त्वगुणे भवसि तदानीं ज्ञानं स्वतः भवति। तर्हि किं कर्तव्यं, तर्हि सत्त्वगुणस्य ज्ञानं तु प्राप्तव्यं, किन्तु यदा सत्त्वगुणः भवति पश्चात् ज्ञानं तु स्वतः भवति। कारणं भगवता उक्तं वर्तते सत्त्वात् संजायते ज्ञानं। यदा अस्माकं चित्तं सत्त्वगुणयुक्तं भवति तदानीं ज्ञानलाभः भवति। रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च, भगवद्गीतायामेव सत्त्वात् संजायते ज्ञानं। यदा चित्ते लोभस्य उदयः भवति चेत् रजोगुणः, प्रमादमोहौ तमसः, प्रमादः भवति मोहः भवति तमोगुणस्य चिह्नानि। यथा शरीरे ज्वरः भवति चेत् ज्वरस्य चिह्नानि भवन्ति। किं किं भवति, यत् शरीरम् आतपते, मुखं तिक्तम् अस्ति,
शरीरे अशक्तिः अस्ति, शिरोवेदना वर्तते, बुभुक्षा नास्ति, पिपासा नास्ति, कश्चित् आह्वयति चेत् न रोचते, तर्हि विविधानि चिह्नानि भवन्ति। यथा कश्चित् एकः रोगः भवति, तस्य रोगस्य विविधानि चिह्नानि भवन्ति। वस्तुतः गुणानामपि विविधानि चिह्नानि भवन्ति। यदा अस्माकं चेतसि तादृशः भावः भवति यद् मया उत्तमस्य कस्यचित् महापुरुषस्य व्याख्यानं श्रोतव्यमस्ति, मया कश्चित् सद्ग्रन्थः आश्रयणीयः वर्तते, अहं किमपि पिपठिष्यामि, अहं शुश्रूषामि, एतादृशः भावः समुत्पन्नः भवति चेत् अस्माभिः किम् अवगन्तव्यं, किं तात्पर्यम् एतस्य, यत् सत्त्वगुणस्य इमानि चिह्नानि सन्ति। अतः मया एतदनुभूयते। अस्माकं मनसि तादृशः कदाचित् रात्रिकालः तमोगुणाय वर्तते, तथापि रात्रौ कदाचित् पठनस्य श्रवणस्य इच्छा भवति, अर्थात् तस्मिन् समये सत्त्वगुणः जागृतः। यस्मिन् समये प्रायः सर्वत्र सर्वेषु तमोगुणस्य आविर्भावः भवति, तस्मिन् समयेपि केचन महानुभावाः तादृशाः भवन्ति येषां चित्ते सत्त्वगुणस्य आविर्भावः भवन्ति। यथा भगवद्गीतायां भगवता द्वितीयाध्याये उक्तं वर्तते, या निशा सर्वभूतानां, तद्वत् अत्र भगवत्पादाः कथयन्ति, यदि एवं प्रकारेण सत्त्वगुणस्याश्रये स्थित्वा कालः याप्यते चेत् स्वाध्यासापनयं कुरु, तेन कारणेन तव अध्यासनिवारणं भविष्यति, अध्यासनिवारणं भविष्यति। अर्थात् मिथ्याज्ञानं नश्यति। अध्यास शब्दस्य त्रयः अर्थाः भवद्भिः स्वीकर्तव्याः। अध्यास शब्द आचार्यचरणैः श्रीमद्वल्लभाचार्यैः एतस्मिन् विषये उक्तं वर्तते। देहाध्यासः, इन्द्रियाध्यासः, प्राणाध्यासः, अन्तःकरणाध्यासः, स्वरूपविस्मृतिः, एतत् पञ्चकं न विस्मर्तव्यम्। देहाध्यासः अर्थात् अयं मम देहः एव आत्मा अस्ति इति देहाध्यासः। आत्मा सदृशम् अन्यत् किमपि न भवति, मम देहः एव आत्मा, तर्हि देहाध्यासः। इन्द्रियाध्यासः अर्थात् मम इन्द्रियाणि एव आत्मतत्त्वभूतानि सन्ति, एतादृशः भावः अर्थात् इन्द्रियाध्यासः। मम यद् अंतःकरणचतुष्टयम् अस्ति तद् अंतःकरणचतुष्टयम् एव आत्मतत्त्वं वर्तते। एतादृशं ज्ञानमपि मिथ्याज्ञानम् इति कृत्वा अध्यासः। प्राणाध्यासः अर्थात् मम शरीरे पंच प्राणाः, पंच महाप्राणाः, पंच उपप्राणाः आहत्य 10 प्राणाः सन्ति, ते 10 प्राणाः एव आत्मतत्त्वरूपाः सन्ति। एतादृशं ज्ञानमपि मिथ्याज्ञानम् अर्थात् अध्यासः अर्थात् प्राणाध्यासः। एवं च स्वरूपविस्मृतिः, मदीयं वास्तविकं स्वरूपं किम् अस्ति तदहं विस्मृतवान्, अहं न जानामि। किं न जानामि, कोऽहम् इत्यस्य प्रश्नस्य उत्तरं नास्ति। तदर्थं केनोपनिषत् पठनीया। यदि अवसरः मिलति चेत् एकवारं केनोपनिषदः अपि पारायणं कर्तव्यम्। तत्र बहु सरलया पद्धत्या अस्माकं ऋषिभिः उत्तमा व्यवस्था तत्र प्रदत्ता वर्तते। केनोपनिषत्, केन इति, केन शरीरं, केन प्राणाः, केन इन्द्रियाणि, एवं प्रकारेण। तर्हि अत्र भगवत्पादाः कथयन्ति, तथा च अस्माभिरपि अत्र अवगन्तव्यमस्ति। आचार्यचरणानां वचनमनुसृत्य द्वयोः महानुभावयोः अत्र सङ्गमः सञ्जातः। आचार्यचरणस्य श्रीमद्वल्लभाचार्यस्य स्मरणं नाम 5 अध्यासाः विशेषतः तैः निर्दिष्टाः सन्ति। आचार्यचरणैः श्रीमद्वल्लभाचार्यैः विशेषतः 5 अध्यासाः निरूपिताः। विशेषरूपेण
इमे एव पंच अध्यासाः सन्ति। के ते? पुनरेकवारं देहाध्यासः, इन्द्रियाध्यासः, प्राणाध्यासः, अंतःकरणाध्यासः, स्वरूपविस्मृतिः। पुनश्च अत्र भगवत्पादाः कथयन्ति यदि सत्वगुणस्य लाभः भवति, यदि सत्वगुणस्य प्राप्तिर्भवति चेद् अध्यासनिवारणं भवति। अर्थात् तर्हि अस्माभिः चर्चा सा कृता आसीत्, सा करणीया आसीत्, सा क्रियते यत् अध्यासशब्दस्य मुख्यरूपेण त्रयः अर्थाः भवन्ति। अध्यासशब्दस्य एकः अर्थः भवति मिथ्याज्ञानं, द्वितीयः अर्थः भवति भ्रमात्मकं ज्ञानं, तृतीयः अर्थः भवति भ्रान्तियुक्तं ज्ञानं। भ्रमः, भ्रान्तिः, मिथ्याज्ञानम् इति अध्यासः। तर्हि त्रयाणामपि भवतु भ्रमः एव भ्रान्ति, भ्रमशब्द पुल्लिङ्गे अस्ति, भ्रान्तिशब्द स्त्रीलिङ्गे अस्ति, एवं च मिथ्याज्ञानम्। अत्र उत्तमः प्रश्नः आगतः, यस्य प्रश्नस्य अस्माभिः पूर्वम् एकवारं चर्चा कृता वर्तते। तथापि निदिध्यासः उपनिषदि अयं प्रयुक्तः शब्दः वर्तते। तर्हि श्रवणं तु गुरोः पूर्वं, मननं तदनन्तरं। शुकरहस्योपनिषदि इदं प्रोक्तं वर्तते। श्रवणं तु गुरोः पूर्वं, मननं तदनन्तरं। तर्हि यदा अस्माभिः श्रवणं क्रियते, यद् ज्ञानं श्रूयते तस्य ज्ञानस्य मननं क्रियते, अर्थात् चिन्तनं क्रियते। तयोर्द्वयोर्यदा पूर्णरूपेण संगतिः भवति तस्मिन् समये अस्माभिः काचित् या अनुभूतिः क्रियते, तर्हि अनुभूतिपूर्णं यद् ज्ञानम् अस्ति तद् ज्ञानम् अर्थात् निदिध्यासनम्। तर्हि अत्र अध्यासशब्दः प्रोक्तः वर्तते। निदिध्यासः वा निदिध्यासनं भिन्नं वर्तते। अनुभूतिपूर्णं ज्ञानम् अर्थात् निदिध्यासशब्दे श्रीमद्भगवद्गीतायाः सम्पूर्णोऽपि सप्तमोऽध्यायः आगच्छति, ज्ञानविज्ञानयोगः। तर्हि अत्र अस्माभिः किं ज्ञेयमस्ति? भ्रमनिवारणं, भ्रान्तिनिवारणं, मिथ्याज्ञानात् निवृत्तिः कदा भवति? यदा सत्वलाभः। सत्वगुणेन वयं सम्पन्नाः भवामः तदा एतद् भवितुमर्हति। तर्हि अत्र पुनरेकवारं भगवत्पादानां यद्वचनमस्ति तद्वचनम् इत्थं वर्तते। सत्वगुणस्याश्रयेण एकः उपायः दर्शितः। विविधाः उपायाः अस्माभिः एतस्मात् पूर्वं यत् पद्यमासीत् तत् पद्यं यदा अस्माभिः पठितं, सः श्लोकः यदा अस्माभिः ज्ञातः, तत्र 4 सोपानानि आसन् अध्यासनिवारणाय। भवद्भिः इदं स्वीकर्तव्यम् एकं सावधानेन। अत्र 16 श्लोकाः सन्ति। 16 श्लोकेषु भगवत्पादैः विविधाः उपायाः निर्दिष्टाः सन्ति। 16 श्लोकानाम् इदं प्रकरणं वर्तते, यस्य प्रकरणस्य नाम वर्तते अध्यासनिवारणं। तर्हि यदा 16 श्लोकानां परिसमाप्तिः भवति तस्मिन् समये अस्माभिः तद् आकलनीयं। किम् आकलनीयम्? अध्यासनिवारणाय भगवत्पादैः कति उपायाः निर्दिष्टाः, किं किं कर्तुं शक्यते अध्यासनिवारणाय। अध्यास अपनयं कुरु, अध्यास अपनयं कुरु इति अध्यासापनयं कुरु, अध्यासापनयं कुरु एतदागच्छति। तर्हि आदौ उक्तं स्वस्मिन् स्थातव्यं, तेन मनोनाशः, तेन वासनानिवारणं, तेन अध्यासपनयनम्। अत्र पुनः उक्तं तमोद्वाभ्यां रजस्सत्त्वात् सत्त्वं शुद्धेन नश्यति, तस्मात् सत्त्वमवष्टभ्य स्वाध्यासापनयं कुरु। तमोगुणस्य नाशः भवतु, रजोगुणस्य नाशः भवतु, सत्त्वगुणस्य आविर्भावः भवतु, तेन शुद्धेन सत्त्वेन अर्थात् शुद्धसत्त्वगुणेन। शास्त्रेषु तथा प्रोक्तं वर्तते यत् सत्त्वगुणः शुद्धः अस्ति। गुणस्य चर्चा बहु विस्तृता वर्तते। इदं प्रकरणं बहु विस्तृतं वर्तते।
यदा सत्त्वगुणस्य पूर्णरूपेण चर्चा भवति, रजोगुणस्य एतद् अर्थात् गुणत्रयस्य मिश्रणं केन प्रकारेण भवति, भगवद्गीतायाः इदानीमेव चर्चायाः अवसरस्तु अस्ति, किन्तु तथापि अहं तथा चिन्तयामि यद् एकवारं 14 अस्माभिः पठ्यते, तस्य पाठः क्रियते, पश्चात् तस्मिन् विषये सुविस्तृतां चर्चां कर्तुं शक्यते, तद् विधास्यामः। भगवतः कृपाप्रसादेन विभोः अनुग्रहेण भविष्यति चेत् तस्मात् सत्वम् अवष्टभ्य, अवष्टभ्य अर्थात् आश्रयं कृत्वा, अवष्टभ्य इति ल्यबन्तरूपं वर्तते सम्बन्धभूतकृदन्तस्य, अर्थात् आश्रयं कृत्वा। सरलया भाषया इदं ज्ञातुं शक्यते। सत्त्वगुणस्य आश्रयं कृत्वा स्वाध्यासापनयं कुरु, अर्थात् मिथ्याज्ञानात् निवृत्तो भव, सत्त्वगुणे प्रवृत्तो भव, तेन मिथ्याज्ञानं स्वतः एव निर्गमिष्यति। अर्थात् यदा सूर्यस्य उदयः भवति अंधकाराय कथनीयं न भवति, यत् सूर्योदयः सञ्जातः, प्रकाशः आगतः, इदानीं त्वं गच्छ, हे अंधकार त्वं गच्छ इति वक्तव्यं न भवति। तद्वत् सत्त्वगुणस्य उदयः भवति, स्वयमेव रजोगुणस्य तमोगुणस्य नाशः भवति। यदि यत्नः कर्तव्यः अस्ति, यदि प्रयत्नः कर्तव्यः अस्ति, यदि प्रयासः कर्तव्यः अस्ति, यदि पुरुषार्थः कर्तव्यः अस्ति चेत् सत्त्वगुणाय पुरुषार्थः कर्तव्यः। पश्चात् एका दशा तादृशी आगमिष्यति, एका स्थितिः तादृशी आगमिष्यति, पश्चात् अस्माकं मनसि सोऽपि भावः न भविष्यति, न स्थास्यति यद् मया सत्त्वगुणस्यैव आश्रयः कर्तव्यः वर्तते, सत्त्वगुणस्यैव आश्रयः कर्तव्यः वर्तते। कारणं महापुरुषाणां स्थितिः तु तादृशी आगच्छति, तादृशी भवति यत् ते सहजावस्थायां भवन्ति। सहजावस्थायां भवन्ति अर्थात् महापुरुषाः यदा स्वपन्ति, अस्माभिः विचार्यते शयनावसरे तु तमोगुणस्य आवश्यकता भवति, किन्तु शयनावस्थायां प्रगाढनिद्रायामपि ते जागृताः भवन्ति। एतस्य तात्पर्यं वर्तते ते इदानीमपि सत्त्वगुणे सन्ति, तत् तात्पर्यं भवति तस्य। कारणं यदा ते सुप्ताः सन्ति, यदा वामकुक्षिं कुर्वन्ति चेदपि ते जानन्ति इदानीं वामकुक्षौ मम शयनं वर्तते। यदा दक्षिणकुक्षिं कुर्वन्ति चेदपि निद्रायां, प्रगाढनिद्रायामपि ज्ञानं भवति यद् मया इदानीं कुक्षिपरिवर्तनं क्रियते। संसारे बहूनाम् एतादृशी स्थितिः न भवति। आरात्रि वामकुक्षितः दक्षिणकुक्षिं, दक्षिणकुक्षितः पुनः वामकुक्षिम्, एवं प्रकारेण आलोड्य सर्वशास्त्राणि तद्वत् सः शय्यायाम् इतस्ततः एवं परिभ्रमति। पुनश्च सः न जानाति यद् मम शय्यायाम् एवं प्रकारेण आरात्रि परिवर्तनं भवति शरीरस्य। तस्मिन् समये अवगन्तव्यं भवति यद् इदानीं तमोगुणे अयं वर्तते। किन्तु प्रगाढनिद्रायां सुप्तः जनः अपि यदा कुक्षिपरिवर्तनं करोति चेदपि बोधः भवति चेत् इदानीम् अहं कुक्षिपरिवर्तनं करोमि, स एव सत्त्वगुणः। यथा भगवान् बुद्धः, तस्य शिष्यः आनन्दः, यदा रात्रौ बुद्धः सुप्तः भवति आनन्दः ध्यानेन पश्यति यद् मम गुरुः केन प्रकारेण स्वपिति, केन प्रकारेण कुक्षिपरिवर्तनं करोति। रात्रौ शयनावसरे या स्थितिः भवति, ब्रह्ममुहूर्ते जागरणावसरे सा एव स्थितिः भवति। अर्थात् शय्यायामपि शारीरिकी विचलितता नास्ति, तस्य अर्थः भवति सत्त्वगुणः। किं वक्तव्यं? तर्हि एवं प्रकारेण अत्र भगवत्पादैः द्वितीयः कश्चित् उपायः दर्शितः वर्तते, येन उपायेन मिथ्याज्ञानस्य निवारणं कर्तुं शक्यते। अस्तु, कालः सञ्जातः, अयं जनः अत्रैव विरमति। द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः परिसमाप्यते। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।